रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालभेद्यम् रं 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 राक्षसान्तं सकलविशेषं रामदूतं नमामि। खं खं खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं खं खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं खं कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपम् खं खं कल्कलचक्रं सकलविशेषं रामदूतं नमामि। इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् सिद्धियोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदिअन्त्यप्रकाशम् इं चित्स्वरूपं सकलविशेषं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलविशेषं रामदूतं नमामि। हं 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 हस्यरूपं फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हं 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 अस्सहंसं सकलविशेषं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं रं रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालभेद्यम् रं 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 राक्षसान्तं सकलविशेषं रामदूतं नमामि। खं खं खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं खं खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं खं कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपम् खं खं कल्कलचक्रं सकलविशेषं रामदूतं नमामि। इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् सिद्धियोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदिअन्त्यप्रकाशम् इं चित्स्वरूपं सकलविशेषं रामदूतं नमामि। सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम्
सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलविशेषं रामदूतं नमामि हं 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 हस्यरूपं फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालम् हं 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 अस्य हंसं सकलविशेषं रामदूतं नमामि रं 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 रक्तवर्णं दिनिकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालभेद्यम् रं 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 राक्षसान्तं सकलविशेषं रामदूतं नमामि खं खं खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं खं खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं खं कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपम् खं खं कल्कलचक्रं सकलविशेषं रामदूतं नमामि इं इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं सिद्धियोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इं सिंहनादम् अमृतकरतलम् आदिअन्त्यप्रकाशम् इं चित्स्वरूपं सकलविशेषं रामदूतं नमामि सं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलविशेषं रामदूतं नमामि हं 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 हस्यरूपं फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यगम्भीरभीमम् हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं करालम् हं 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 अस्य हंसं सकलविशेषं रामदूतं नमामि इति श्रीरामदूतस्तोत्रम्।